ஜெய புவனேஸ்வரி. ஹரி ஓம். இப்போது இங்கே சங்கீத இது அவர் பாட சொல்லுவோம். நீ பாடுப்பா. பாடின்னு இருப்பார். கொஞ்ச நேரத்தில் ஆச்சாரியால் இங்கே பூஜைக்கு வருவார். எல்லோரும் சந்திரமௌலீஸ்வர பூஜையை தரிசனம் பண்ணுவோம். எல்லோரும் எந்திரிங்க. எல்லாருக்கும் இந்த அபரிஜிதா ஆப்போசிட், அதானது 2 இதே தெருவில் ஸ்கூலில் ஆகாரம் இருக்குது. எல்லோரும் ஆகாரம் கழிச்சுட்டு இங்கே வரலாம். எல்லாருக்கும் ஒரு சின்ன அறிவிப்பு. இப்போ சந்திரமௌலீஸ்வரர் பூஜை போதும் பாத பூஜை பண்ணுறவா பண்ணலாம்.
ಶಾರದೆ ಕರುಣಾನಿಧೆ ಸಕಲ ನವಾಂಬ ಸದಾ ಜನ ಭರ್ಮಭೂಷಣ ಭೂಷಿತೆ ವರರತ್ನಮೂಳಿ ವಿರಾಜಿತೆ ಭರ್ಮಭೂಷಣ ಭೂಷಿತೆ ವರರತ್ನಮೂಳಿ ವಿರಾಜಿತೆ ಶಮದಾಯಿನಿ ಕರ್ಮಮೋಚಿನಿ ನಿರ್ಮಲಂ ಕುರು ಮಾನಸಂ ಶಾರದೆ ಕರುಣಾನಿಧೆ ಸಕಲ ನವಾಂಬ ಸದಾ ಜನ अंतरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोऽन्दन्ति शुक्रास्तानः पश्यग्रस्यो न भवन्तो शिवेन मा चक्षुषा पश्यता पश्चिमया तनुलोपस्पृशतत्वशं मे सर्वागुम् अग्निगुं रप्सुषतो मे भौमै वच्चोपलको जोनिधत्ता यदतः संप्रयतीरः मनदताहते तस्मादानद्यो नामस्तदा वो नामानि सिन्धवः यत्प्रेषिता वरुणेन काश्येभकं सममर्गता तदा नोदिन्द्रो वो यतेस्तस्मादापो अनुस्थना अवकामग्रस्यन्दमाना अवीवरतबोधिकम् इन्द्रो पश्यक्तिभद्रेस्तस्मात् वार्णामबोधिकम् देवो देवाप्यदश्नत्स्यन्दमानाय तावकम् उदानिशं महेरितस्मादुदकमुच्यते आपो भद्रा शतविलापासुरग्ने सोमो विभ्रत्यापयिताः तीव्रोरसोपथपुचामरङ्गमापा प्राणेन सह वर्चसागन् आदित्पश्चाद्यतवाषणान्त्यामाघोषो गच्छति भाङ्गासाम् मन्ये धेजानो वृतस्य हिरण्यवर्णातमय्यतावः आपोहिष्ठामयो भुवस्थानभोर्जे तथातरा महेरणाय चक्षसे यो वश्यवतमोरसस्तस्य भाजयते हरः कुशतीर्वमातरः तस्मा अरङ्गमामभो यस्य क्षयाय जिन्वथा आपो जनयथा जनः दिविश्वयस्वान्तरिक्षे यतस्व पृथिव्या सम्भव ब्रह्मवच्च समसि ब्रह्मवच्च सायत्वा अवाग्रहान् गृह्णाति आप्यायस्व समेतते विश्वतः सोमवृष्ट्यम् भवावाजस्य सङ्गते आप्यायस्व वलिन्दवसोमविश्वाभिरोतिभिः भवानस्य प्रथस्तमः सन्देवयागुं सुसमयन्तवाजाः संवृष्ट्यान्यभिमादिशाः
शम्भवे नमः। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो दैशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या दैश शिवतमा शिवं बभूवते नमः। शिवाशरव्या यातमतया नो रुद्रपडया। या ते रुद्रशिवा तनोरघोरामा प्रकाशिनी। तया सर्वाशन्तमया गिरिशन्ताभिलाकशीः। यामिषं गिरिशन्तहस्ते विकर्षस्तवे। शिवाङ्गिरप्रदां कुर्माधिपुंसे पुरुषं जगत्। शिवेन वचसा त्वा गिरिशाच्छावदापसि। यथागः सर्वविद्यगदयश्वतं सुमनामसद। अध्यमोदधिभक्तात् प्रथमो दैव्यो वृषक। अनेकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः। असौ यस्ताम्रो तरुणोत्तमभ्यस्तु मङ्गलः। ये देवागुं रुद्राभिलो ऋक्षशिलाः सहस्रशोमेशागुं हेड धीमहे। असौ यो वसत्पतिनीलग्रीवो विलोहितः। उदैनं गोपालकृषण्डकृषण्डदहार्यः। उदैनं विश्वाभूतानिषदृष्टो प्रयादिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय वीरुषे। अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। नमं च धन्वनस्वभयोरात्रियोच्च। याश्वते हस्तैषवत्पराता भगवोपव। अपदत्यधनस्तकं सहस्राक्षशते शुभे। निषेद्य शल्यानां मुखा शिवो नः सुमना भव। विद्यन्तनप्रवर्तिनो विशल्यो पाणवागं पुरा। अनेशन्नस्तेषव आपदस्य विशङ्गतिः। या ते हेतर्मे हस्तमहस्ते बभूवते धनुः। नमस्ते अस्मायुधायानागदाय दृष्टवे। उभाभ्यामुदते नमो बाहुभ्यां तव धन्वने। वरिते धन्वनो हेतिरस्मान् गृणत्व विश्वदः। अथो यैषुनिस्तमादे अस्मन् विधेहितम्। नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाय कालाभ्य रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशां च पतये नमो नमो वृक्षेभ्यो हिर्येभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय कृषेमते पतीनां पतये वृषाय विज्ञासनेन्नानां पतये हरिकेशायोपवीतये पुष्टानां पतये नमो नमो भवस्य हेत्ये जगतां पतये रुद्राय ददामिने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमो भवन्तये वानवस्कृताय औषधीनां पतये नमो नमः उच्चैर्घोषाय ग्रन्थयते वत्तीनां पतये नमो नमः कृत्स्नवेदाय तावते सत्त्वनां पतये नमः। नमः सामानाय व्याधिनीनां पतये नमो नमः ककुहाय निषङ्गिने स्तेनानां पतये नमो नमो निषङ्गिने सुविमते तस्कराणां पतये वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः स्मृगाविभ्योतिकागुंसभ्योमुष्टदां पतये नमो नमो शिवभ्यो नक्तञ्चरद्धप्रवृन्दानां पतये नमो नमः उष्णेशिने गिरिचराय कुलञ्चानां पतये नमो नमः शिवभ्यो धन्वानिभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छभ्यो निसुजद्भ्यश्च वो नमो नमो अस्यभ्यो नित्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो तावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः व्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः गणाभ्यश्च गणपतेभ्यश्च वो नमो नमः वृत्सेभ्यो वृत्सपतिभ्यश्च वो नमो नमः भ्रातेभ्यो भ्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विलोपेभ्यो विश्वलोपेभ्यश्च वो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमः रथेभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेना
संग्रहेतुभ्यश्च वो नमो नमस्तक्षभ्यो नमस्कारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्माणेभ्यश्च वो नमो नमः पुण्यष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईशकृभ्यो गन्धर्भ्यश्च वो नमो नमः गवेभ्यश्च वो नमो नमः श्वभ्यश्वपदेभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः प्रवर्तिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च विविष्टाय च नमो मेढष्टमाय च यशमदे च नमो ह्रस्वाय च मनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवे च जिराय च नमः शीघ्र्याय च शीघ्राय च नमः ऊर्ण्याय च स्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो दक्षिण्याय च बुद्ध्याय च नमः सौभ्याय च प्रजचर्याय च नमो याम्याय च क्षेम्याय च नमो रुर्याय च हल्याय च नमः श्लोक्याय च वसान्याय च नमो मन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आसुरताय च नमः शूराय च विन्दते च नमो वर्मिणे च वरोचने च नमो बिल्मिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दभ्याय च अनन्याय च नमो विष्णवे च प्रभुजाय च नमो दुर्गाय च प्रहिताय च नमो निशङ्किने च शिवपदे च नमस्ते च वेदायुधने च नमः स्वायुधाय च धन्वने च नमः स्तुत्याय च रक्षाय च नमः काट्याय च दीप्याय च नमः सोत्याय च सरस्याय च नमो महात्याय च वैशन्ताय च नमः कोप्याय च वक्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः हीध्वयाय च नप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमः साम्राय कारुणाय च नमः शृङ्गाय च पदये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्ते च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च नमस्तेभ्याय च नमोऽन्याय च नमः भार्याय च भार्याय च नमः प्रचरणाय च उत्तरणाय च नमः आचार्याय च भार्याय च नमः शस्याय च लेन्द्याय च नमः शिगत्याय च प्रभाग्याय च नमः हिरण्याय च प्रवध्याय च नमः किगुंशराय च क्षयणाय च नमः कवर्तिने च हस्तये च नमो बलोष्ठ्याय च कृत्याय च नमः स्तल्प्याय च लेख्याय च नमः पाट्याय च परेष्ठाय च नमो प्रदय्याय च विपेष्ट्याय च नमः पाकं सव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय च लप्याय च नमः ऊर्ण्याय च सोर्ण्याय च नमः पर्ण्याय च रत्नसत्याय च नमो पुराणाय च विघ्नते च नमः आख्यते च प्रख्यते च नमो वक्किरेभ्यो देवानागो हृदयेभ्यो नमो विक्षेपकेभ्यो नमो विचिन्तकेभ्यो नमः आयुधतेभ्यो नमः आवेवकेभ्यो यावे अन्धतस्पदे दरिद्रं नीललोहिता येषां पुरुषाणाम् येषां पशूनां माभेर्मा रोगो येषां किञ्चनामवत् यावे रुद्रशिवातलो शिवा विश्वाः भेषति शिवा रुद्रस्य भेषति दयानो मृडधीपसे इमानो रुद्राय नमसे नवर्तिने क्षेत्रीराय प्रभरामहे मतिं यथा नश्यवसद्यपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् महापुरं मृडाना रुद्रातनामयस्मृति क्षेत्रीराय नमसा विधेमते यच्छन्तयोश्रमणरायते पिता ततश्यामतवरुद्रप्रणीकौ मानवक्षन्तपदमानवक्षितम् मानवं मोदमातरं प्रियामानस्तनवोर्ध्वरीर्षः मानस्तोके तनये मान आयुषमानो घोषमानो श्रेष्ठीर्षः वीरान् मानो रुद्रभावितो
तनयाय मृडया मेढष्टमशिवतमशिवानस्वनाभव परमे वृक्षायुधन्विधाय कृत्तिं वसानाचरपिनाकं विप्रदागहे विकीर्तविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रं हेदयाम्यमस्मन्निवहन्तुताः सहस्राणि सहस्रधा भवोस्तव हेदयः वासामीशानो भगवत्वराजीनामुखाकृति सहस्राणि सहस्रशो ये रुद्राजिभूम्याः एषां सहस्रयोजने मधन्वानि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे भवाभि नीलग्रीवाः श्रीकण्ठाः शर्वावतः क्षमातराः नीलग्रीवाः श्रीकण्ठादिवकुं रुद्रावपश्रिताः ये वृक्षेण तस्मिन् जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्तवर्तिनः ये अन्ये च विविध्यन्ति पात्रेषु विपदोषान् ये महान्मतिरक्षयाय तदायुक्ताः ये तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिनः ये एतावन्तश्च भूयापुंसश्च दिशो रुद्रामितस्थिरे येषां सहस्रयोजने वधन्वानि तन्मसे नमो रुद्रेभ्यो ये पृथिव्याये अन्तरिक्षे ये दिव्ये रावण्णं पातो वृषभ्यस्तेभ्यो दशप्राजे दशदक्षिणा दशप्रदेशेभ्यो वीर्येभ्योद्भवास्तेभ्यो नमस्ते नो प्रयन्तु तेयं विस्मायश्चाद्वेष्टितमोलं भेदधामि ब्रह्मणे यदामहे सुदर्भिं पुष्टिवर्धनं गुरुवारकमिव वन्दनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नोयोऽस्योषधेषु यो रुद्रो विश्वाभुवनाविवेशलस्मै रुद्राय नमो अस्तु तमश्रयस्विषस्सुरन्वायो विश्वस्य क्षेत्रवेषदस्य यक्षामहेशो रसाय रुद्रन्नमो हृद्देवमुसरन्तवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्ववेशोऽयं शिवाभिमदर्शनः एते सहस्रमेकं वाचा मृत्योमत्याय हन्तवे आदियज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे भागे चाराक्षिणो अग्ना विष्णो सजोषसेमावर्धन्तु भाग्यः युम्ने वाजेभिरागतम् वाजस्तमे प्रसवस्तमे प्रयतिस्तमे प्रसिदिस्तमे धीतिस्तमे कृतस्तमे सरस्तमे श्लोकस्तमे श्रावस्तमे श्रुतिस्तमे ज्योतिस्तमे सुमस्तमे प्राणस्तमे वानस्तमे ध्यानस्तमे तत्समे चित्रञ्चमहाभीरञ्चमे वाक्चमे मनस्तमे चक्षुस्तमे श्रोत्रञ्चमे नक्षस्तमे बलञ्चमहोदस्तमे सहस्रमहायुस्तमे जराचमहात्मातमे तनोस्तमे धर्मतमे वर्धतमे ज्ञानितमे स्थानितमे परोगंसितमे शरीराणितमे ज्येष्ठञ्चमहाधिपत्यञ्चमे मन्यस्तमे भामस्तमे मस्तमे भस्तमे जयमातमे महिमातमे वधिमातमे प्रतिमातमे भस्मातमे ग्राभयातमे वृद्धञ्चमे वृद्धिस्तमे सत्यञ्चमे श्रद्धातमे जनच्चमे धनञ्चमे वसस्तमे त्रिविष्टमे प्रेरातमे मोदस्तमे जातञ्चमे जलिष्यमाणञ्चमे सूक्तञ्चमे सुकृतञ्चमे वित्तञ्चमे वेद्यञ्चमे भूतञ्चमे भविष्यञ्चमे सुगन्धमे सुपथञ्चमे रुद्धञ्चमे रुद्धिस्तमे वृद्धञ्चमे वृत्तिस्तमे मदिस्तमे सुमदिस्तमे श्रञ्चमे मयस्तमे प्रियञ्चमे कामस्तमे गावस्तमे सोमरसस्तमे भद्रञ्चमे श्रेयस्तमे वस्यस्तमे यशस्तमे भगस्तमे द्रविणञ्चमे यन्दातमे धर्तातमे क्षेमस्तमे धृतिस्तमे विश्रञ्चमे महास्तमे संविच्चमे ज्ञात्रञ्चमे सोस्तमे प्रसोस्तमे सीरञ्चमे लयस्तमर्दञ्चमे मृदञ्चमे यक्ष्मञ्चमे नामयच्चमे जीवादस्तमे दीर्घायत्वञ्चमे नवित्रञ्चमे वयञ्चमे सुगञ्चमे शयनञ्चमे सूषातमे सुदिनञ्चमे ऊर्तमे सौहृदातमे वयस्तमे रसस्तमे कृतञ्चमे मधुतमे सद्धिस्तमे सवेदिस्तमे नक्षिस्तमे पृष्टिस्तमे दैत्यञ्चमोद्भिज्यञ्चमे रयस्तमे राजस्तमे पुष्टञ्चमे पुष्टिस्तमे विभुतमे प्रभुतमे भूतमे भूयस्तमे पूर्णञ्चमे पूर्णतरञ्चमे क्षितिस्तमे भूयवास्तमे क्रंसमे क्षत्रमे देवयस्तमे यवास्तमे माषा
नमस्तमे नमस्तमे रश्मिस्तमे राभ्यस्तमे जगदिष्टम नमस्तमे दर्यावस्तमे इंद्रायवस्तमे नेत्रावरणस्तमे शनस्तमे प्रस्थानस्तमे शुक्रस्तमे नंदीतमहाग्रहणस्तमे वैश्वदेवस्तमे ध्रुवस्तमे वैश्वानरस्तमे रुद्रास्तमे विद्याज्ञास्तमे इंद्राग्रस्तमे वैश्वदेवस्तमे रुद्रियास्तमे मारेन्द्रस्तमे आदित्यस्तमे सावित्रस्तमे सारस्वतस्तमे भौष्णस्तमे वाग्देवतस्तमे हारिरोधनस्तमे विद्वस्तमे बर्हिस्तमे वेदिस्तमे विष्णयास्तमे सुरस्तमे कृतास्तमे ग्रावाणस्तमे सर्वस्तमो परमास्तमे द्विजमनेकमे त्रोणकरसस्तमे वायुज्ञानतमे भूतरुष्टमहाकर्णीयस्तमहाब्दीर्घन्तमे हरिधानन्तमे ग्रहास्तमे सरस्तमे पुरोडाशास्तमे कृतास्तमे रुद्रस्तमे स्वराकारस्तमे भाग्यस्तमे धर्मस्तमे अर्घस्तमे सूर्यस्तमे प्राणस्तमे सुमेधस्तमे पृथिवीतमे दिलिस्तमे द्यौस्तमे शक्वरे नन्वरयोधिरस्तमे यज्ञेन कल्पन्तामुत्तमे सामतमे स्वामस्तमे युस्तमे दीक्षातमे तमस्तमर्गस्तमे प्रपञ्चमे होरात्रयो वृष्ट्याबृहद्रसन्धरेतमे यज्ञेन कल्पेताम् अर्भास्तमे वत्सास्तमे त्रिविष्टमे त्रिवीतमे नित्यवाक्तमे नित्योवीतमे पञ्चाविष्टमे पञ्चावीतमे त्रिवत्सस्तमे त्रिवत्सातमे त्रियवाक्तमे त्रियोवीतमे वृष्ठवाक्तमे वृष्ठौवीतम उक्षातमे वशातमे ऋषभस्तमे रेणस्तमे ऋष्णान्तमे रेणस्तमायुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् पानो यज्ञेन कल्पताम् ध्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् विश्वोत्रै यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादशमे तिस्रष्टमे पञ्चदशमे सप्तदशमे नवदशमे एकादशतमे त्रयोदशतमे पञ्चदशतमे सप्तदशतमे नवदशतमे एकविंशतिष्टमे त्रयोविंशतिष्टमे पञ्चविंशतिष्टमे सप्तविंशतिष्टमे नवविंशतिष्टमे एकत्रिंशत्तमे त्रयस्त्रिंशत्तमे चतुष्षष्टमे षोडशतमे द्वादशतमे षोडशतमे विंशतिष्टमे चतुर्विंशतिष्टमे षाविंशतिष्टमे द्वात्रिंशत्तमे सप्तविंशत्तमे चत्वारिंशत्तमे चतुश्चत्वारिंशत्तमे अष्टाचत्वारिंशत्तमे पादश्चप्रसवश्चाभिजश्च कृतश्चतुमश्चमोद्धातव्यश्रियश्चाञ्चायनश्चाञ्चश्चभो भुवनश्चाधिपतिश्चा मनोर्यज्ञे बृहस्पतिरुद्धामदानि विश्वे देवासो पृथिवीमा धर्मावाहिपुंसे मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुपदिष्यामि मधुपदीं देवेभ्यो वाचमुद्यागतुं शोषेण्याः मनुष्येभ्यः सम्मा देवामन्तु शोभायै पितरो नुमदन्तो ॐ शान्तिः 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 सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमिं विश्वतो कृत्वा अद्यतिष्ठद्दशाङ्गुलम् पुरुषमेवेदकं सर्वम् यद्बोधयच्च भव्यम् पुरानुतत्त्वस्येषाणः हिरण्येनातिरोहति वेदावानस्य महिमा अधोऽध्यायाकृष्टपूरुषः आदोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोद्भवतैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वं चक्रामत् शासनानशने अभि तस्मात् विराटजायत विराटोऽधिपूरुषः स जातोऽत्यरिच्यत पश्चात् भूमिमसो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीदाध्यम् ग्रीष्मयुद्धः शरद्धविः सप्तास्यासन्वरिधयः त्रिसप्तसमिधः कृताः देवा यज्ञं तन्वानाः अवद्धन् यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमकृतः तेन देवा यजन्त साध्या ऋषयश्च ये तस्मात् यज्ञात् सर्वहुतः संभृतं वृषदाज्यम् वशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे छन्दागुंसि जज्ञिरे तस्मात्
यजुस्तस्मादजायत तस्मादश्वा अजायन्त एके चोभयादतः गावो हजज्ञिरे तस्माज्जाता अजावयः यत्पुरुषं यदतुः कल्पयन् मुखं किमस्सकौ बाहो कावोरोपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ओरोदरस्य यद्वैश्यः पद्भागं श्रोत्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्ष्णाद्यौ समवर्तत पद्भ्यां भूमिर्दिशश्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिमधनुयदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशश्चरस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भोजः पृथिव्येन साच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टामिदधद्रोपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेदं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्धः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यादपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचं ब्राह्मं जनयन्तः देवाग्रेतरब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवाः सन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्योः अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाणा अमुं मनिषाणा सर्वं मनिषाणा तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 जातवेदसे सुनवाम सोमवराति यतो निदहाति वेदः स नः परिषदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः ओश्च पृथ्वी बहुलान उर्वे भवातोकायतनयाय शय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावादुरितादिपर्षे अग्ने अत्रिमन्मनसा गृणादोऽस्माकं बोध्यहितातनूना ऋतनाजितगुं सहमानमुग्रमग्निगोहवेम परमात्सरस्तात् शनः परिषदति दुर्गानि विश्वाक्षामद्देवो अधिदुरितात्यग्निः रत्नोषिकमेड्योध्वरेषु सनाच्च होदाम्यस्य स्वाञ्चाग्ने तनवं विप्रयस्वास्पभ्यं च सौभगमायजस्व गोभिर्जुष्टमयिजो निषिक्तन्तुलेन्द्रविष्णोर्सञ्चरेम नागस्य पृष्ठमपि संवसानो वैष्णवेल्लोकैः मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं
यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्यामस्तिनादप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मिनां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतुमान् देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान् निर्णुद मे गृहात् गन्धद्वारान्दुराधर्षान् नित्यपुष्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियं मनसः काममाकोतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयतां यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि मे गृहे निज देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यः कर्णी यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतङ्गावो दास्योऽश्वान् विन्देयं पुरुषानहम् महादेव्ये च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आभिर्गीर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोत्रभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अथ देस्यामा ब्रह्म प्रावादिष्पदन्नो माहासीत् ॐ शान्तिः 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 हरिः ॐ श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यं धर्मप्रचारेति दक्षं योगी गोविन्दपादाप्तसन्न्यासदीक्षं धर्मप्रचारेति दक्षं योगी गोविन्दपादाप्तसन्न्यासदीक्षं दुर्वादिगर्वापनोदं पद्मपादादिशिष्यालिसंसेव्यपादं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यं
शङ्काद्रिदम्भोलिलीलं किङ्कराशेषशिष्यालिसन्त्राणशीलं शङ्काद्रिदम्भोलिलीलं किङ्कराशेषशिष्यालिसन्त्राणशीलं बालार्कनिकाशचेलं बोधिताशेषवेदान्तगूढार्थजालं श्रीशङ्कराचार्यवर्यं शङ्काद्रिदम्भोलिलीलं किङ्कराशेषशिष्यालिसन्त्राणशीलं बालार्कनिकाशचेलं बोधिताशेषवेदान्तगूढार्थजालं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् रुद्राक्षमाला विभूषं चन्द्रमौळीश्वराराधनावाप्ततोषं रुद्राक्षमाला विभूषं चन्द्रमौळीश्वराराधनावाप्ततोषं विद्राविताशेषदोषं भद्रपूगप्रदं भक्तलोकस्य नित्यं श्रीशङ्कराचार्यवर्यम् रुद्राक्षमाला विभूषं चन्द्रमौळीश्वराराधनावाप्ततोषं विद्राविताशेषदोषं भद्रपूगप्रदं भक्तलोकस्य नित्यं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् पापाटवीचित्रभानुं ज्ञानदीपेन हार्दं तमोवारयन्तं पापाटवीचित्रभानुं ज्ञानदीपेन हार्दं तमोवारयन्तं द्वैपायनप्रीतिभाजं सर्वतापापहामोघबोधप्रदं तं श्रीशङ्कराचार्यवर्यम् पापाटवीचित्रभानुं ज्ञानदीपेन हार्दं तमोवारयन्तं द्वैपायनप्रीतिभाजं सर्वतापापहामोघबोधप्रदं तं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् राजाधिराजाभिपूज्यं रम्यशृङ्गाद्रिवासैकलोलं यतीड्यं राजाधिराजाभिपूज्यं रम्यशृङ्गाद्रिवासैकलोलं यतीड्यं राकेन्दुसङ्काशवक्त्रं रत्नगर्भे भवक्त्राङ्घ्रिपूजानुरक्तं श्रीशङ्कराचार्यवर्यम् राजाधिराजाभिपूज्यं रम्यशृङ्गाद्रिवासैकलोलं यतीड्यं राकेन्दुसङ्काशवक्त्रं रत्नगर्भे भवक्त्राङ्घ्रिपूजानुरक्तं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् श्रीभारतीतीर्थगीतं श्रीभारतीतीर्थगीतं शङ्करार्यस्तवं यः पठेद्भक्तियुक्तः सोऽवाप्नुयात् सर्वमीष्टम् शङ्कराचार्यवर्यं प्रसादेन तूर्णं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यं सर्वलोकैकवन्द्यं भजे देशिकेन्द्रं श्रीशङ्कराचार्यवर्यम् श्रीशात्मभूमुख्य सुरार्चिताङ्घ्रिं
श्रीकण्ठशर्वादिपदाभिधेयं श्रीशात्मभूमुख्यसुरार्चिताङ्घ्रिं श्रीकण्ठशर्वादिपदाभिधेयं श्रीशङ्कराचार्य हृदाब्जवासं श्रीचन्द्रमौळीशमहं नमामि श्रीशङ्कराचार्य हृदाब्जवासं श्रीचन्द्रमौळीशमहं नमामि श्रीचन्द्रमौळीशमहं नमामि चण्डांशु सीतांशु कृशानुनेत्रं चण्डीशमुख्यप्रमथेड्यपादं चण्डांशु सीतांशु कृशानुनेत्रं चण्डीशमुख्यप्रमथेड्यपादं षडास्य नागास्य सुशोभिपार्श्वं श्रीचन्द्रमौळीशमहं नमामि षडास्य नागास्य सुशोभिपार्श्वं श्रीचन्द्रमौळीशमहं नमामि श्रीचन्द्रमौळीशमहं नमामि द्रव्यादिसृष्टि स्थितिनाशहेतुं द्रव्यादितेजांस्यपि भासयन्त्रं द्रव्यादिसृष्टिस्थितिनाशहेतुं द्रव्यादितेजांस्यपि भासयन्तं पौव्यायुधादिस्तुतवैभवं तं श्रीचन्द्रमौळीशमहं नमामि पौव्यायुधादिस्तुतवैभवं तं श्रीचन्द्रमौळीशमहं नमामि श्रीचन्द्रमौळीशमहं नमामि मौलीस्फुरज्जनुसुतासितांशुं व्यालेश संवेष्टितपाणिपादं मौलीस्फुरज्जनुसुतासितांशुं व्यालेश संवेष्टितपाणिपादं शूलादिनानायुधशोभमानं श्रीचन्द्रमौळीशमहं नमामि शूलादिनानायुधशोभमानं श्रीचन्द्रमौळीशमहं नमामि श्रीचन्द्रमौळीशमहं नमामि लीलाविनिर्धूतकृतान्तदर्पं शैलात्मजा संश्रितवामभागं लीलाविनिर्धूतकृतान्तदर्पं शैलात्मजा संश्रितवामभागं शूलानिर्भिन्नसुरार्दिसङ्गं
श्रीचन्द्रमौलीशमहं नमामि शूलाग्रनिर्भिन्नसुरार्दिसङ्गं श्रीचन्द्रमौलीशमहं नमामि श्रीचन्द्रमौलीशमहं नमामि शतैश्रुतीनां परिगीयमानं यतैर्मुनैन्द्रैः परिसेव्यमानं शतैश्रुतीनां परिगीयमानं यतैर्मुनीन्द्रैः परिसेव्यमानं न ते सुरेन्द्रैः अभिपूज्यमानं श्रीचन्द्रमौलीशमहं नमामि न तै सुरेन्द्रैः अभिपूज्यमानं श्रीचन्द्रमौलीशमहं नमामि श्रीचन्द्रमौलीशमहं नमामि मत्तेभकृत्या परिशोभिताङ्गं चित्ते यतीनां सततं वसन्तं मत्तेभकृत्या परिशोभिताङ्गं चित्ते यतीनां सततं वसन्तं वित्तेशमुख्यैः परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि वित्तेशमुख्यैः परिवेष्टितं तं श्रीचन्द्रमौलीशमहं नमामि श्रीचन्द्रमौलीशमहं नमामि हंसोत्तमैश्चेतसि चिन्त्यमानं संसारपाथो ईशमहं नमामि तं सामगान प्रियमष्टमूर्तिं श्रीचन्द्रमौलीशमहं नमामि श्रीचन्द्रमौलीशमहं नमामि नाताघहं नित्यचिदेकरूपं नाताघहं नित्यचिदेकरूपं सतां गतिं सत्यसुखस्वरूपं नाताघहं नित्यचिदेकरूपं सतां गतिं सत्यसुखस्वरूपं हतान्धकं हृद्यपराक्रमं तं श्रीचन्द्रमौलीशमहं नमामि हतान्धकं हृद्यपराक्रमं तं श्रीचन्द्रमौलीशमहं नमामि मायातिगं ॐ विराजमेव तैराप्वाय जमानो वरुन्धे
अश्वस्य सर्वधाय नानारूपा भवन्ति तस्मात् नानारूपा पशवः बहुरूपा भवन्ति पशवः समृद्धये सत्यं त्वर्ते न परिषिञ्चते प्रातः अग्निर्वारतम् असर्वादित्यः सत्यम् अग्निमेव तदादित्येन सायं परिषिञ्चते अग्निनादित्यं प्रातः तावदस्य नोकस्य नार्निर्नरिष्टिः नान्तो न पर्यन्तोऽस्ति यस्यैवं विदुषोऽग्निहोत्रं जुह्वति य उचैन देवं वेद सोमो वा एतस्य राज्यमादत्ते यो राजा संराज्यो वा सोमेन यजते देवसुवामेतानि हविगुंषि भवन्ति एतावन्तो वै देवानागुंसवाः त एवास्मै सवान् प्रयच्छन्ति त एनं पुनः सुवन्ति राज्याय देवसुराजा भवति
payang kayaknya. विश्वेभ्यो हि विश्वेभ्यो विश्वेभ्यो हि त्वा हि विश्वेभ्यो विश्वेभ्यो हि त्वा हि त्वा भुवनेभ्यो भुवनेभ्यस्त्वा हि त्वा भुवनेभ्यः त्वा भुवनेभ्यो भुवनेभ्यस्त्वा भुवनेभ्यस्परि भुवनेभ्यस्त्वा भुवनेभ्यस्परि भुवनेभ्यस्परि भुवनेभ्यो भुवनेभ्यस्परि त्वष्टा परि भुवनेभ्यो भुवनेभ्यस्परि त्वष्टा परित्वष्टा परित्वष्टा जानत त्वष्टा परित्वष्टा जानते त्वष्टा जानत त्वष्टा जानत साम्नः साम्नो जानत त्वष्टा जानत साम्नः अजानत साम्नः साम्नो जानत साम्नः कविः साम्नः साम्नो जानत साम्नः कविः साम्नः कविः साम्नः कविः साम्नः इति साम्नः कविरिति कविः ऋणया ब्रह्मणो ब्रह्मणऋणया ब्रह्मणः ऋणचित् ऋणया ब्रह्मणो ब्रह्मणऋणया ब्रह्मणस्पतिर्ब्रह्मणऋणया ब्रह्मणस्पतिः ऋणया इतृणयाः ब्रह्मणस्पतिर्ब्रह्मणो ब्रह्मणस्पतिर्द्रुहो द्रुहः ब्रह्मणस्पतिर्द्रुहः पतिर्द्रुहो हन्ता द्रुहः पतिर्द्रुहो हन्ता द्रुहो हन्ता महो हन्ता द्रुहो हन्ता महः हन्ता महो हन्ता महऋतस्य महो हन्ता महऋतस्य महो महऋतस्य धर्तरि ऋतस्य महो महऋतस्य धर्तरि ऋतस्य धर्तर्यृतस्य धर्तरि धर्तरीति धर्तरि इमामग्ने शरणिं मे मृषो न इममध्वा नय्यमगामदूरात् आविष्पिता प्रमातिः सोम्यानां भ्रमीरस्य ऋषिगृन्मर्त्यानां मनुष्वदग्ने अङ्गिरस्वदङ्गिरो ययाति वत्सदाने पूर्ववच्छूचे अच्छायाह्यवहादेव्यञ्जनमासादय बर्हिषि यक्षी च प्रियम् एतेनाग्ने ब्रह्मणा वा वृधस्वशक्ति वायुत्ते च कृमा विदावा उत प्रणेष्यभिवस्यो अस्मान् सन्नस्रुतसुमत्या वाजावत्या हरिः ॐ हरिः ओम् इषेत्वोर्जेत्वा वायवस्था देवो वः सविता प्रार्पयतु श्रेष्ठतमाय कर्मणे
स यथार्द्रैधाग्नेरभ्याहिता पृथग्धो मा विनिश्चरन्त्येवं वा अरेस्य महतो भूतस्य निःश्वसितमेतद्यदृग्वेदो यजुर्वेदः सामवेदो थर्वाङ्गिरस इतिहासः पुराणं विद्या उपनिषदश्लोकाः सूत्राण्यनुव्याख्यानानि व्याख्यानान्यस्यैवैतानि निःश्वसितानि आग्निवेश्यादाग्निवेश्यशाण्डिल्याच्चानभिम्लाताच्चानभिम्लात आनभिम्लाता दानभिम्लात आनभिम्लाता दानभिम्लातो गौतमान् गौतमस्सैतव प्राचीनयो ज्ञाभ्याग्गो सैतव प्राचीनयो ज्ञौ पाराशर्यात् पाराशर्यो भारद्वाजात् भारद्वाजो भारद्वाजा च गौतमाच्च गौतमो भारद्वाजात् भारद्वाजः पाराशर्यात् पाराशर्यो वैजवापायनात् वैजवापायनः कौशिकागनेः कौशिकागनिः घृतकौशिकात् घृतकौशिकः पाराशर्यागणात् पाराशर्यागणः पाराशर्यात् पाराशर्यो जातुकर्ण्यात् जातुकर्ण्य आसुरागणाच्च यास्काच्चासुरागणस्त्रैवणे स्त्रैवणिरौपजन्धने रौपजन्धने रासुरे रासुरिर्भारद्वाजात् भारद्वाज आत्रेयादात्रेयो मान्टेर्मान्टिर्गौतमा गौतमो गौतमात् गौतमो वात्स्यात् वात्स्य शाण्डिल्यात् शाण्डिल्यः कैशोर्यात् काप्यात् कैशोर्यः काप्यः कुमारहारितात् कुमारहारितो गालवा गालवो विदर्भी कौण्डिन्याद् विदर्भी कौण्डिन्यो वत्सनपातो बाभ्रवा वत्सनपात् बाभ्रवः पथः सौभरात् पन्थाः सौभरो यास्या दाङ्गिरसादयास्य आङ्गिरस आभूते स्त्वाष्ट्रादाभूतिस्त्वाष्ट्रो विश्वरूपात् त्वाष्ट्राद् विश्वरूपस्त्वाष्ट्रो शुभ्यामश्विनौ दधी च आथर्वणाद्दध्यङ्गाथर्वणो थर्वणो दैवादधर्वा दैवो मृत्यो प्राद्भग्गुंसनान् मृत्युः प्राद्भग्गुंसनः प्रद्भग्गुंसनात् प्रद्भग्गुंसन एकर्षे रेकर्षिर्विप्रजित्तेर्विप्रजित्तिर्व्यष्टेर्व्यष्टिः सनारोत्सनारुः सनातनात् सनातनः सनगा सनगः परमेष्ठिनः परमेष्ठि ब्रह्मणो ब्रह्मस्वयंभु ब्रह्मणे नमः पूर्णमिदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ आपोहहाप आपोहयद्यद्धाप आपोहयत् हयद्यद्ध हयन्महतेर्महतेर्यद्ध हयन्महतेः यन्महतेर्महतेर्यद्यन्महतेर्विश्वं विश्वं महतेर्यद्यन्महतेर्विश्वं महतेर्विश्वं विश्वं महतेर्महतेर्विश्वमायन्नायन् विश्वं महतेर्महतेर्विश्वमायन् विश्वमायन्नायन् विश्वं विश्वमायन् दक्षं दक्षमायन् विश्वं विश्वमायन् दक्षम् आयन् दक्षं दक्षमायन्नायन् दक्षं दधाना दधाना दक्षमायन्नायन् दक्षं दधानाः दक्षं दधाना दधाना दक्षं दक्षं दधाना दनयन्तेर्दनयन्तेर्दधाना दक्षं दक्षं दधाना दनयन्तेः दधाना दनयन्तेर्दनयन्तेर्दधाना दधाना दनयन्तेरग्निमग्निं दनयन्तेर्दधाना दधाना दनयन्तेरग्निम् दनयन्तेरग्निमग्निं दनयन्तेर्दनयन्तेरग्निम् अग्निमेत्यग्निं ततो देवानां देवानां तदस्ततो देवानां नरनर्देवानां तदस्ततो देवानां निहे देवानां नरनर्देवानां देवानां निरवर्तता वर्तत निर्देवानां देवानां निरवर्तता निरवर्तता वर्तत निर्निरवर्तता सुरसुरवर्तत निर्निरवर्तता सुः अवर्तता सुरसुरवर्तता वर्तता सुरेक एको असुरवर्तता वर्तता सुरेकः
असुरेक एको असुरसुरेकः कस्मै कस्मा एको असुरसुरेकः कस्मै एकः कस्मै कस्मा एकः कस्मै देवाय देवाय कस्मा एकः कस्मै देवाय कस्मै देवाय देवाय कस्मै देवाय हविषा हविषा देवाय कस्मै देवाय हविषा देवाय हविषा हविषा देवाय देवाय हविषा विधेम विधेम हविषा देवाय देवाय हविषा विधेम हविषा विधेम विधेम हविषा हविषा विधेम विधेमेति विधेम यश्चिदापो महिना पर्यपश्यद्दक्षन्दधाना दनयन्तिरग्निं यो देवेष्वधिदेवय क आसीत् कस्मै देवाय हविषा विधेम आयस्तदन्थरोदसी विभासा श्रवाभिष्टश्रवस्यस्तरुत्रः बृहद्भिर्वादयस्थविरेभिरस्मे रेवद्भिरग्ने वितरं विभाहि निर्वद्वसो सदमिद्धेह्यस्मे भूरितोकायतनयाय पश्वः पूर्वीरिषा बृहतीरारे अघाः अस्मे भद्रासौ श्रवसानि सन्तो पुरोण्यग्ने पुरुधात्वाया सुताते अस्यां पुरोनिहित्वे पुरवारसन्ते अग्ने वसुविधते राजनित्वे हरिः ओम् अग्न आयाहि वीतये गृणाणो हव्यदातये निहोता सत्सि बर्हिषि ॐ हाउ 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 सेतुंस्तर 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 दुस्तराहान् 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 दानेन दानं दानेन दानं दानेन दानं हाउ हाउ अहमस्मि प्रथमजाहृताः स्याः हाउ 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 सेतुंस्तर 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 दुस्तराहान् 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 अक्रोधेन क्रोधम् अक्रोधेन क्रोधम् अक्रोधेन क्रोधम् हाउ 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 पूर्वं देवेभ्यो अमृतस्य हाउ
दुस्तर दुस्तराहान् दुस्तराहान् दुस्तरान् श्रद्धया श्रद्धां श्रद्धया श्रद्धां श्रद्धया श्रद्धां हौ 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 यो मा ददाति स इदेवमाः हावाहाहाहात् हौ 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 सेतुंस्तर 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 दुस्तराहान् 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 सत्येनानृतं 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 हौ हौ अहमन्नमन्नमदन्तमाहाद्मि हौ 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 वा शागतिः शागतिः तदमृतं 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 स्वर्गच्छ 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 ज्योतिर्गच्छ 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 सेतुंस्ति त्वाः चतुराः ॐ सोऽयमात्माध्यक्षरमोङ्कारोऽधिमात्रं पादामात्रा मात्राश्च पादाः अकार उकारो मकार इति जागरितस्थानो वैश्वानरोकारः प्रथमा मात्रा आप्तेरादिमत्वाद्वाप्नोति ह वै सर्वान् कामानादिश्च भवति य एवं वेद स्वप्नस्थानस्तैजस उकारो द्वितीया मात्रा उत्कर्षादुभयत्वाद्वोत्कर्षति ह वै सर्वान् ज्ञानसन्ततिं समानश्च भवति नास्या ब्रह्मवित्कुले भवति य एवं वेद सुषुप्तस्थानः प्राज्ञो मकारस्तृतीया मात्रा मितेरपीतेर्वा ह वै सर्वमपीतिश्च भवति य एवं वेद अमात्रश्चतुर्थो व्यवहार्यः प्रपञ्चोपशमः शिवोऽद्वैत एवमोङ्कार आत्मैव आत्मनात्मानं य एवं वेद य एवं वेद ॐ
यो वेदादौ स्वरः प्रोक्तो वेदान्तप्रतिष्ठितः यः परः